रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः चतुर्दशः पाठः अह आह च अजीजः सरलः परिश्रमी च आसीत् सः स्वामिनः एव सेवायां लीनः आसीत् एकदा सः गृहं गन्तुम् अवकाशं वाञ्छति स्वामी चतुरः आसीत् सः चिन्तयति अजीजः इव न कोऽपि अन्यः कार्यकुशलः एष अवकाशस्य अपि वेतनं ग्रहीष्यति एवं चिन्तयित्वा स्वामी कथयति अहं तुभ्यम् अवकाशस्य वेतनस्य च सर्वं धनं दास्यामि परम् एतदर्थं त्वं वस्तुद्वयम् आनय अह आह च इति एतत् श्रुत्वा अजीजः वस्तुद्वयम् आनेतुं निर्गच्छति सः इतस्ततः परिभ्रमति जनान् पृच्छति आकाशं पश्यति धरां प्रार्थयति परं सफलतां नैव प्राप्नोति चिन्तयति परिश्रमस्य धनं सः नैव प्राप्स्यति कुत्रचित् एका वृद्धा मिलति सः तां सर्वां व्यथां श्रावयति सा विचारयति स्वामी अजीजाय धनं दातुं न इच्छति सा तं कथयति अहं तुभ्यं वस्तुद्वयं ददामि परं द्वयम् एव बहुमूल्यकं वर्तते प्रसन्नः सः स्वामिनः समीपे आगच्छति अजीजं दृष्ट्वा स्वामी चकितः भवति स्वामी शनैः शनैः पेटिकाम् उद्घाटयति पेटिकायां लघुपात्रद्वयम् आसीत् प्रथमं सः एकं लघुपात्रम् उद्घाटयति सहसा एका मधुमक्षिका निर्गच्छति तस्य च हस्तं दशति स्वामी उच्चैः वदति अह द्वितीयं लघुपात्रम् उद्घाटयति एका अन्या मक्षिका निर्गच्छति सः ललाटे दशति पीडितः सः अत्युच्चैश्चित् करोति आह इति अजीजः सफलः आसीत् स्वामी तस्मै अवकाशस्य वेतनस्य च पूर्णं धनं ददाति शब्दार्थः लीनः संलग्न तल्लीन वांछति चाहता है कोपि कोई भी आनय लाओ अहः कष्टसूचक व्यय आह पीड़ा सूचक व्यय आने तुम लाने के लिए निर्गच्छति निकलता है इतस्ततः इधर उधर धराम पृथ्वी को प्राप्स्यति पाएगा व्यथाम दुख को सद्यः तत्काल अर्पय ते दो उद्घाटयति खोलता है दशति दस्ती है काटती है अत्युच्चैः बहुत जोर से चित करोति चिल्लाता है